47th दशकम् एकदा दधिविमाथकारिणीः मातरं समुपसेदिवाल्भवा स्तन्यलोलुपतया निवारय अङ्गम् एत्य पपिवान् पयोधरौ अर्धपीतकुचकुड्मले त्वयि स्निग्धहास मधुराननाम्बुजे दुग्धमीश दहने परिश्रुतं धर्तुमाशु जननी जगामते सामिपीतरसभङ्गसङ्गतः क्रोधभार परिभूतचेतसा मन्थदण्डम् उपगृह्य पाडितं हन्तदेव दधिभाजनं त्वया उच्चलध्वनितम् उच्चकैस्तदा सन्निशम्य जननी समादृता त्वद्यशो विसरवद् ददर्श सा सद्य एव दधि विस्तृतं क्षितौ वेदमार्गपरिमार्गितं वृषा त्वाम् अवीक्ष्य परिमार्गयन्त्यसौ तन्ददर्श सुकृतिन् उलूखले दीयमान नवनीत मोतवे त्वां प्रगृह्य बत भीतिभावना भासुरानन सरोजमाशु सा रोषरूषितमुखी सखी पुरोः बन्धनाय रशनाम् उपादधे बन्धुमिच्छति यमेव सज्जनः त्वं भवन्तम् अयि बन्धुम् इच्छति सानुयुज्य रशना गुणान् बहु द्रव्यङ्गुलोनम् अखिलं किलैक्षत विस्मितोत्स्मितसखी जनेक्षिताः स्विन्नसन्न वपुषं निरीक्ष्यताः नित्यमुक्त वपुः अपि अहो हरेः बन्धमेव कृपयान्वम् अन्यथाः स्थीयतां चिरम् उलूखले खल इति आगता भवनमेव सा यदा प्रागुलूखल बिलान्तरे तदा सर्पिरर्पितम् अदन्नवास्थिताः यद्यपाशसुगमो विभो भवाः संयतः किमु सपाशयानयाः एवमादि दिविजैः अभिष्टुतो वातनाथ परिपाहि मां गतात् 48th दशकम् मुदासुरौघैस्त्वम् उदारसम्मदैः उदीर्य दामोदर इति अभिष्टुतः मृदूदरः स्वैरमुलूखले लगः न दूरतो द्वौ ककुभौ उदैक्षथाः कुबेरसूनुः नलकूबराभिधः परो मणिग्रीव इति प्रथां गतः महेश सेवाधिगत श्रेयोन्मदौ चिरं किल त्वत् विमुखावखेलताम् सुरापगायां किल तौ मदोत्कटौ सुरापगायत् बहु यौवतावृतौ विवाससौ केलिपरौ स नारदो भवत्पदैकप्रवणो
निरीक्षत भिया प्रिया लोकम् उपार्थवाससं पुरो निरीक्ष्यापि मदान्धचेतसौ इमौ भवद्भक्त्युपशान्ते सिद्धये मुनिर्जगौ शान्तिमृते कुतः सुखम् युवाम् अवाप्तौ ककुभात्मतां चिरं हरिं निरीक्ष्याथ पदं स्वमाप्नुतम् इतीरितौ तौ भवदीक्षणस्पृहाः गतौ व्रजान्ते ककुभौ बभूवतुः अतन्त्रम् इन्द्रद्युगं तथाविधं समेयुषा मन्थरगामिना त्वया तिरायित उलूखल रोधनिर्धुतौ शिराय जीर्णौ परिपातितौ तरु अभाजि शाकिद्वितयं यदा त्वया तदैव तत् गर्भतलान्निरेयुषा महात्विषा यक्षयुगेन तत्क्षणात् अभाजि गोविन्द भवान् अपि स्तवैः इह अन्यभक्तोऽपि समेष्यति क्रमात् भवन्तमेतौ खलु रुद्रसेवकौ मुनिप्रसादात् भवदङ्घ्रिमागतौ गतौ वृणानौ खलु भक्तिम् उत्तमाम् ततस्तरुद्धारण दारुणारवः प्रकम्पि सम्पातिनि गोपमण्डले विलज्जित त्वज्जननी मुखे क्षीणाः व्यमोक्षिनदेन भवान् विमोक्षदः महीरुहोर्मध्यगतो भतार्भको हरे प्रभावात् अपरीक्षितो अधुना इति ब्रुवाणैः गमितो गृहं भवान् मरुत्पुराधीश्वर पाहि मां गतात्।